नमः सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। Sorry, कृतिका भगिनी। नमस्ते भगिनी, श्रूयते वा? श्रूयते। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। अथ माहेश्वरसूत्राणि ऐ उन् ऋक् एओङ् ऐ औ हयवरट् लन् न्यमङ्गणनं झबै घडदश् जबगडदश् खप षटत षटतौ कपै शशसर् हल् इति माहेश्वराणि सूत्राणि। स्थानयत्नविवेकः अपूह विसर्जनीयानां कण्ठः इचूयशानां ताडु ऋटुरषाणां मूर्धा दितुलसानां दन्ताः उपुपद्मानीयानाम् ओष्ठौ न्यमङ्गणनानां नासिका च एदैतोः कण्ठताडु ओदौतोः कण्ठोष्ठं वकारस्य दन्तोष्ठं जिह्वामूलीयस्य जिह्वामूलं नासिकानुस्वारस्य यत्नः द्विधा आभ्यन्तरबाह्यश्च आभ्यन्तरप्रयत्नः पञ्चधा स्पृष्ट ईषत् स्पृष्ट ईषत् विवृत विवृत संवृतभेदात् तत्र स्पृष्टं प्रयतनं स्पर्शाणाम् ईषत् स्पृष्टम् अन्तःस्थानाम् ईषद् विवृतम् ऊष्मणां विवृतं स्वराणां तस्वस्य अवर्णस्य प्रयोगे संवृतं प्रक्रियादशायां तु विवृतम् एव बाह्यप्रयत्नस्तु एकादशधा विवारः संवारः श्वासः नादः घोषः अघोषः अल्पप्राणः महाप्राणः उदात्तः अनुदात्तः स्वरितश्चेति करविवारा श्वासा अघोषाश्च हषत्संवारा नादाघोषाश्च वर्गाणां प्रथम तृतीय पञ्चमायणश्च अल्पप्राणाः वर्गाणां द्वितीय चतुर्थौ चलश्च महाप्राणाः पादयो मावसाना पक्षाः यणः अन्तस्थाः शल ऊष्मानः अचस्वराः इक्खा इक्खा इति कखाभ्यां प्राक् अद्यविसर्गसदृशजिह्वामूलीयः इप्फा इप्फा इति कफाभ्यां प्राक् अद्यविसर्गसदृशः उपध्मानीयः अम् अह इत्यसः परो अनुस्वार विसर्गौ स्वरसन्धि प्रकरणम् इको यनचि एचो यवायावः वान्तो हि प्रत्यये धातो तन्निमित्तस्यैव क्षय्यजय्यौ शक्याते क्रय्यस्तदत्ते भय्यप्रवये च छन्दसि एकपूर्वपरयोः अन्तादिवच्च षट्पटुक्रोरसिद्धः आत्गुणः वृद्धिरेचि एदेदत्युत्सु आटश्च उपसर्गादिति धातौ वासुप्यापिशलेः ओतंशसोः इङ्गी पररूपम् ओमाङ्गोश्च उस्य परान्तात् अतो गुणे अव्यक्तानुकरणस्यात इतौ नाम्रेडितस्यान्त्यस्य वा नित्यमाम्रेडिते दाचि अकस्यवर्णे दीर्घः प्रथमयो पूर्वस्यवर्णः तस्मात् चो नः पुंसि नादिचि दीर्घादसि च वाचन्दसि अमिः पूर्वः सम्प्रसरणाञ्च हेङ्गपरान्तादीन् नसीनतोश्च तितौ
परस्य अटोरोर्वृतादप्लुते हसी च प्रथमाध्यायस्य प्रथमपादः वृद्धिरादै अडेन् गुणः इको गुणवृद्धि न धातु लोप आर्धधातुके निधि च दीधि वे वीटां हलोऽन्तर्याः संयोगः मुखानासिका वचनोऽनुनासिकः तुल्यास्य प्रयत्नं च वर्णं नाच्छदौ ईदूते द्विवचनं प्रगृह्यम् अदसोमात् शे निपातये काजनाम् ओत् सम्बुद्धौ शाकल्यस्येतावनाशे मुयः ऊ ईदूतौ च सप्तम्यर्थे दाधाद्वदा आद्यन्तवदेकस्मिन् अष्टमाध्यायस्य चतुर्थपादे हल् सन्धि प्रकरणं स्तोष्टुनाष्टुः न पदान्तातोरणं स्तोषि शात् यरोनुनासिके अनुनासिको वा अचोरहाभ्यां द्वे अनचि च नादिन्याक्रोशे पुत्रस्य शरोचि त्रिप्रभृति शाकटायनस्य सर्वत्र शाकल्यस्य दीर्घादाचार्याणां जलाञ्जषि अव्यासे चर्च खरी च वावसाने अणोप्रकृष्यस्यानुनासिकः अनुस्वादस्य ययि परसवर्णः वा पदान्तस्य तोर्लि उदस्थास्तम्भो पूर्वस्य झयोः षट्चोटि हलो यमाम्यमी लोपः झरो झरि सवर्णे उदातानुदातस्य त्वरितः नोदात्तत्वरितोदयम् गार्ग्यकास्यपगालवानाम् अष्टमाध्यायस्य तृतीयपादे रुत्तविसर्ग आगमप्रकरणानि मतुवसोरु सम्बुद्धौ छन्दसि अत्रानुनासिकः पूर्वस्य तु वा आटोति नित्यम् अनुनासिकात् परोऽनुस्वारः समश्रुति पुमखय्यम् परे नच्चव्यप्रदाम् उभयस्तष्टु दीर्घादटी समानपादे नृणपे पतवान् पायो कानां रेडिते डोडे लोपः रोरि खरवसानयोर्विसर्जनीयः रोसुपि भो बहु अहो अपूर्वस्य योषि व्योर्लघु प्रयत्नतर शाकटायनस्य लोपः शाकल्यस्य ओतो गार्ग्यस्य च पदे हरि सर्वेषां मोनुस्वारः नश्चापदान्तस्य झरि मोरादि समक्वौ हेम परे वा न परेणः नो कुक्तुक्षरि दस्सीटुट् नश्च सीटु नमो ह्रस्वादचि नमुन् नित्यम् मयमुयोः वा विसर्जनीयस्य सः षट्परे विसर्जनीयः वाशरि कुप्पौ च सोपदादौ इनश्शः नमस्पुरस्सोर्गत्योः इडुपपदस्य सा प्रत्ययस्य सम्यक् धन्यवादाः। विसर्गसन्धिप्रकरणे स्मः, यत्र विसर्गस्य उत्पत्तिः तथा विसर्गस्य भिन्नानि कार्याणि अस्माभिः अधीयमानानि सन्ति। एतावता अस्माभिः आदौ ज्ञातं यत् विसर्गः भाषायां स्वयं न भवति, सर्वदापि रेफादेव विसर्गस्य उत्पत्तिः भवति पाणिनीयक्रमे। तत्र रेफः कथं भवति इति पश्यामः चेत् कदाचित् प्रकृतौ मूलरूपेण अथवा आदेशत्वेन केवलरेफः भवति। पुनर्, प्रातर्, अन्तर् इत्यादिषु अव्ययेषु रेफः स्वयम् अस्ति। भ्रातर्, भ्रातुर् इत्यादि ऋकारान्तशब्दानां तत्र गुणः विधीयते। गुणः वयं जानीमः उरण्रपरः इत्यनेन रपरः भवति, तदा तु तत्र रेफः भवति।
सः रुः नास्ति। अन्यत्र कथं भवति रेफः इति चेत् सोऽपि आदेशरूपेण निष्पद्यते। तत्र सकारस्य स्थाने, पदान्तस्य सकारस्य स्थाने ससजुषो रुः इत्यनेन रुत्वं विधीयते। प्रायेण 90% इत्यत्र रुत्वादेव निष्पन्नः रेफः भवति। उभयविधस्यापि रेफस्य खरवसानयोर्विसर्जनीयः इति सूत्रेण खरिपरे अथवा अवसाने विसर्गः भवति। अवसानं नाम किं? वर्णानाम् अभावः अवसानसंज्ञकः भवति। वर्णानाम् अभावः कदा भवति? केवलं कश्चित् शब्दः, यथा रामः, रामौ, रामाः इति पृथक् पृथक् पदानि वदामः, तत्र अवसानम् अस्ति। अपि च वाक्ये यदा वयं संहिता विवक्षाधीना इति वदामः, तत्र यदि संहिताभावः विवक्ष्यते, संहिता नास्ति इति यदा विवक्षा, तदा तत्रापि यथा अहं रामः गच्छति इति वदामि चेत् तत्र अवसानम् इत्येव तात्पर्यं, नो चेत् तत्र मध्ये विसर्गः भवितुं नार्हति। अतः अवसाने विसर्गः भवति, खरि परे अपि विसर्गः भवति। खर्वर्णे परे यदा विसर्गः भवति तदा सः विसर्गत्वेनैव न तिष्ठति, अग्रे यः कोऽपि आदेशः भवत्येव। केनचिदिदं पृष्टमासीत्, कदा वा प्रक्रियायां खरवसानयोर्विसर्जनीयः इत्यत्र वयं समापयितुं शक्नुमः वा इति चेत् अवसानं चेदेव अत्र समापयितुं शक्नुमः। ओन्ली इन् केस् आफ् अवसान can we stop any prakriya at kharvasanayorvisarjaniyah. If it is not avasana, then it has to go further on to one of these. We will never stop at visarga unless it is avasana. यदा अवसानं नास्ति, अग्रे खर्वर्णः अस्ति, तदा औत्सर्गिकरूपेण खरिपरे विसर्जनीयस्य सकारादेशः विधीयते विसर्जनीयस्य सः इति सूत्रेण। तस्य अपवादत्वेन कानिचन सूत्राणि सन्ति। शर्परे विसर्जनीयः तथा वा शरि इत्येताभ्यां सूत्राभ्यां विसर्गस्य विसर्ग एव विधीयते। सकारादेशस्य अपवादरूपेण शर्परे खयि तत्र क्ष च इत्यादिषु शर्वर्णः खर्वर्णः अग्रे शर्वर्णः अस्ति चेत् तत्र शर्परे विसर्जनीयः इत्यनेन विसर्गस्य स्थाने विसर्ग एव विधीयते नित्यम्। अत एव क्षमः क्षामः इत्यत्र विसर्गः पूर्णतया उच्चारणीयः। वाशरि इत्यनेन तु विकल्पेन विसर्गस्य स्थाने विसर्गः विधीयते। क्षमः क्षामः समीहनः तत्र विसर्गस्य विसर्गः विकल्पेन भवति। यदा विसर्गस्य विसर्गः नास्ति पक्षे विसर्जनीयस्य सः इत्यनेन सकारादेशे कृते क्षामः समीहनः इति सकारद्वयम् अपि श्रूयते। अपरः अपवादः अस्ति कुप्वोः कः पौच इति। ककारे खकारे परे विसर्गस्य स्थाने जिह्वामूलीयः विसर्गश्च विधीयते। विधानद्वयमपि अनेनैव सूत्रेण क्रियते, अतः रूपद्वयम् एकेनैव सूत्रेण निष्पद्यते। रामः कः रामः कः इति। एवमेव पकारे फकारे वा परे उपध्मानीयः विसर्गश्च अनेन सूत्रेण विधीयते। अस्य अपवादत्वेन अग्रे बहूनि सूत्राणि सन्ति। सोपदादौ इणश्शः नमस्पुरसोर्गत्योः इदुपधस्य च प्रत्ययस्य इत्येवं बहूनि सूत्राणि सन्ति, यैः जिह्वामूलीयम् उपध्मानीयं च बाधित्वा अवर्णाद् उत्तरस्य विसर्गस्य सकारादेशः इण उत्तरस्य विसर्गस्य षकारादेशः विधीयते।
एतानि सूत्राणि अधुना लघुसिद्धान्तकौमुद्यां न सन्ति, किन्तु सरलानि एव। यथा यत्र यत्र नमस्करोति इति भवति तत्र नमस्पुरसोर्गत्योः इति सूत्रम्। अन्यत्र निस् निर् इत्येतेषां शकारः यथा निष्फलं, निष्प्रत्यूहं, दुष्करम् इत्यादि भवति, तत्र इदुदुपधस्य च प्रत्ययस्य इत्येवं भिन्नैः सूत्रैः तत्र सत्वं षत्वं विधीयते। बहुभिः पृष्टं कथं ज्ञायते इति। तस्य ज्ञानार्थं तु तान्येव सूत्राणि पठनीयानि, तद्विना न ज्ञायते इत्येव तात्पर्यम्। तथापि प्रोजेक्ट् करणवेलायां कुत्रापि तादृशाः सन्ति चेत् मां प्रष्टुमर्हन्ति तत्र किं सूत्रम् इति। विशिष्य यत् सूत्रम् अस्ति तदहं वक्तुं शक्नोमि। एतावद् अस्माभिः अधीतं. So we have completed the pathway where a sakara is converted to repha, which is converted to visarga, and then the visarga is modified in various ways. Actually, those which come in this section are the actual visarga sandhis, because they are modifications or transformations of the visarga. But this pathway takes a detour in some places, especially when there is a ru. Yatra rutvam bhavati tasya roho kharipare visargaha avasane visargaha स्वरे मृदुव्यञ्जने वा परे तत्र कार्यद्वयं सम्भवति उत्वं यकारलोपौ इति। अद्य उत्वस्य विषये वयं जानीमः। अस्तु, तत्र उत्व विधायकं प्रथमं सूत्रमस्ति, सूत्रद्वयमस्ति। वस्तुतः इदं सूत्रद्वयमपि स्वरसन्धिप्रकरणस्य अन्ते एव दृष्टम् अस्माभिः। अतोरोरप्लुतादप्लुते हषि च इति। ऋत उत् इति सूत्रात् उत् इति अनुवर्तते। उत् नाम उकारः आदेशः भवति। कदा भवति? अति इत्यपि अनुवर्तते। अतः अति इति सप्तमी, उत् इति प्रथमा, अतः अप्लुतात् इति पञ्चमी, अप्लुते इति सप्तमी। अप्लुतात् अतः, अप्लुते अति किं भवति? उत् भवति। कस्य स्थाने भवति? रोः स्थाने। अत्र रोः इति षष्ठी विभक्तौ स्थानी निर्दिश्यते। रु इत्यस्य षष्ठी भवति रोः इति। यथा गुरु इत्यस्य षष्ठी गुरोः इति, एवं रु इत्यस्य षष्ठी रोः इति भवति। ऋत्वरूपस्य रेफस्य स्थाने इति तात्पर्यम्। उत् नाम उकारः आदेशः भवति। कदा भवति? अप्लुतादतः परस्य रोः उः स्यात् अप्लुते अति। अत् इति स्मरन्ति वा? तपरस्तत्कालस्य बहुकालात् पूर्वम् अधीतम् अदेङ्गुणः इत्यादिषु यत्र तकारः योज्यते तपरः भवति। तपरः वर्णः तत्कालस्य सवर्णस्य ग्राहकः भवति। अतः अ इत्युक्ते अकारस्य 18 प्रभेदाः। ह्रस्वः, दीर्घः, प्लुतः, उदात्तानुदात्तः, स्वरिताः, अनुनासिक अननुनासिकाः इत्येवं सर्वेपि अकाराः भवन्ति। अत् इति तपरः क्रियते चेत् केवलं ह्रस्वः अकारः एव भवति इति तात्पर्यम्। अतः अप्लुतः इत्यपि अस्ति। न प्लुतः अप्लुतः इत्युच्यते। किमर्थम् अप्लुतग्रहणं क्रियते इति अनन्तरं पश्यामः। अत्र मुख्यः प्रश्नः आदौ यदा पश्यामः तदा एव प्रश्नः उदेति। इदं सूत्रं षष्ठाध्याये अस्ति। षष्ठाध्यायः सपादसप्ताध्याय्यां विद्यते। रु कुत्र अस्ति? ससजुषोरुः इति सूत्रम्।
ऋत्वविधायकं सूत्रं भवति ससजुषो रुः इति। तच्च कुत्र विधीयते? अष्टमाध्याये द्वितीयपादे 8 to 66 is the ऋत्वविधायक सूत्र ससजुषो रुः। त्रिपाद्याम् अस्ति ऋत्वविधायकं सूत्रम्। इदं तु सपादसप्ताध्याय्याम् अस्ति। तर्हि असिद्धत्वं न भवति वा इति प्रश्नः। तत्र पूर्वमपि प्रायः कदाचित् उक्तमस्ति। असिद्धत्वस्य बाधकाः केचन अंशाः भवन्ति। यथा अपवादः अस्ति चेत् असिद्धत्वं न प्रवर्तते। एवमेव आश्रयात् सिद्धत्वम् इति किञ्चित् पदम् उपयुज्यते। सो आश्रयात् सिद्धत्वम् इत्यस्य कः अर्थः? यः सूत्रप्रवृत्तौ मुख्यः आश्रयः भवति, आधारः भवति। इदं सूत्रम् अतोरोरप्लुतादप्लुते इति सूत्रेण किमुच्यते? रोः स्थाने उकारः भवति इत्युच्यते। अत्र मुख्यः आश्रयः कः इति चेत् रुः। ऋत्वम् अस्ति चेदेव रोः स्थाने उकारादेशः विधातुं शक्यते। यदि रुः असिद्धः भवति तर्हि इदं सूत्रं नैव प्रवर्तितुं शक्नोति। This sutra acts on ru as the main participant. Ru is the sthani. So if there is no ru, this sutra is totally pointless. You can never ever apply the sutra because the main ashraya, the main substratum for the sutra is not there. So in such cases, by the fact that a sutra in the Sapada Saptadhyayi directly depends on a product of the Tripadi, tatra asiddhatvam na pravartate. Kimartham? Sutrarambha samarthyat. Tatra sutram ekam sutram yadi paninina uktam tarhi tasya sutrasya kimapi tatparyam bhavedeva. वृथा किमपि सूत्रं न प्रणीयते महर्षिणा। यदि सूत्रं प्रणीतमस्ति तर्हि तस्य उदाहरणं निश्चयेन दर्शनीयम्। उदाहरणं दर्शनीयं चेत् तत्र असिद्धत्वस्य बाधः भवेदेव। अत एव by this it's a very common sense principle. Basically it's not nothing we call it by a complicated sounding name, but it's very evident when you are directly calling out to somebody who is in the Tripadi. If it is asiddha, then the whole thing collapses. The structure doesn't make sense. So a direct dependence. Remember the earlier case, lopashakalyasya being asiddha to adgunaha is not like that. Adgunaha is not directly calling upon anything which is done by lopashakalyasya. It does not. It can act in a million other places where lopashakalyasya is not involved. There is no direct dependency. But in this context, there is a direct dependency. Ashrayah asti ataha roho siddhatvam bhavati. Sasajusho ruhu iti sutram tripadyam asti chedapi idam sutram prati asiddham na bhavati iti tatparyam. Kimartham idam sutram atra sthapitam? तत्र ससजुषो रुः इति उक्त्वा तदनन्तरम् अतोरोरप्लुतादप्लुते इति वक्तुं शक्यते किल इति प्रश्नः भवति। किन्तु तस्य उत्तरमपि प्रायः इदानीं भवद्भिः ज्ञातमेव। We don't stop with उत्वा। उत्वानन्तरम् अस्माभिः अन्ये स्वरसन्धयः मुख्यतः गुणः पूर्वरूपं करणीयमस्ति। यत्र यत्र विसर्गस्य उत्वं भवति तत्र विसर्गस्य उत्वं तेन सह गुणः अथवा उत्वं गुणः पूर्वरूपम् इत्येव क्रमः भवति। अतः तेषां सन्धीनां प्रवर्तनार्थं तत्र सपादसप्ताध्याय्याम् इदं सूत्रं स्थापितमस्ति। सो अतोरोरप्लुतादप्लुते इत्यस्य कः अर्थः? ह्रस्वः अकारः अस्ति। ह्रस्वात् अकाराद् अनन्तरं रुः अस्ति। पुनः अग्रे ह्रस्वः अकारः अस्ति। सो अतः अति ह्रस्व अकारात् परस्य रोः ह्रस्वे अकारे परे।
सो रोः पूर्वं परं च ह्रस्वः अकारः अस्ति चेत् तदा रोः स्थाने उत्वं भवति। शिवर् अर्च्यः इत्यस्ति, तत्र शिवस् इति स्थिते ससजुषोरुः इत्यनेन सकारस्य स्थाने ऋत्वं विहितम्। इदानीं शिव इत्यत्र ह्रस्वः अकारः, अग्रे ऋ रुः ऋत्वात् निष्पन्नः रेफः, अग्रे पुनः ह्रस्वः अकारः। इदानीं रोः स्थाने उकारः क्रियते, शिव उ अर्च्यः इति। शिव उ अर्च्यः। अग्रे वयं जानीमः आद्गुणः इत्यनेन अकार उकारयोः। सो शिव उ इत्यत्र अकार उकारयोः स्थाने आद्गुणः इत्यनेन गुणः भवति, शिवो अर्च्यः। पुनश्च एङः पदान्तादति इत्यनेन ओकार अकारयोः स्थाने ओकारः पूर्वरूपं भवति, शिवोर्च्यः इति रूपं। बहु प्रसिद्धं, रामोऽपि बालोऽपि सर्वत्र भवति किल। अतः अतोरोरप्लुतादप्लुते इति विसर्गस्य क्षम्यतां रोः ह्रस्व अवर्णात् परस्य रोः ह्रस्व अकारे परे उकारादेशः विधीयते अनेन सूत्रेण। अन्यः प्रश्नः बहुभिः पृष्टः। यदा अत् इत्यनेनैव ह्रस्वः अकारः तत्कालस्य अकारस्य ग्रहणं भवति, तर्हि अप्लुतादप्लुते इति किमर्थम् इति। तदपि आश्रयात् सिद्धत्वं साधयितुमेव। किमस्ति अस्माभिः प्रायः प्लुतप्रगृह्य अचिनित्यम् इत्यत्रापि दृष्टं, प्लुताः स्वयं न भवन्ति, दूराद्धूते च इत्यादिभिः सूत्रैः अष्टमाध्याये त्रिपाद्याम् एव प्लुतविधानं क्रियते। यदि उदाहरणार्थम् एकम् उदाहरणं वदामि, इदानीं राम इति शब्दः अस्ति। राम इत्यत्र ह्रस्वः अकारः अस्ति, अग्रे त्रिपाद्याम् अस्य ह्रस्वस्य अकारस्य प्लुतविधानं क्रियते। इदानीं प्लुतविधानं तु कुत्र क्रियते? त्रिपाद्यां क्रियते। त्रिपादी इति चेत् इदम् असिद्धं भवति। इदम् असिद्धं भवति चेत् अस्य सूत्रस्य दृष्ट्या अत्र किमस्ति? ह्रस्व अकारः अस्ति इत्येव इदं सूत्रं चिन्तयति। As far as atororapluta is concerned, the conversion of a hrasva akara to a pluta akara happens in the tripadi. So if that is asiddha, then even if something is going to get converted to a pluta, we know that there will be a pluta, but because pluta is asiddha, this sutra would still treat it as a hrasva akara and it would still apply. So what Panini is doing here is again employing that ashraya. He is directly calling out aplutad aplute. When he mentions pluta, the moment he mentions pluta, the asiddhatva, that curtain is broken down. Just like when he specifically calls out to roho, the asiddhatva of ru is blocked. Similarly, when he specifically calls out aplutad aplute, the tripadi curtain for pluta is removed. So, in the absence of aplutad aplute, this sutra would treat pluta as asiddha and would also apply on cases where there is the possibility of a pluta. Plutasya asiddhatvat hrasvah akarah ityeva matva tatrapi tasya pravrittihi abhavishyat. Yada tu plutah sakshat asmin sutre ashriyate tada plutasya asiddhihi na bhavati. प्लुतः अस्ति चेत् इदं सूत्रं न प्रवर्तते। अप्लुतात् ह्रस्व अकारात् परस्य अप्लुते ह्रस्व अकारे परे उत्वम् इति तात्पर्यम्।
यदि नावगतं गत्वा पुनः शृण्वन्तु. It's a very subtle point. Once you think of Purvatra Siddham a couple of times, you will understand. How does Rama become Rama with Pluta? It depends. There are many sutras in Pluta Vidhana. Asmabhihi tu kevalam duradhute cha iti ekameva sutram drishtam. Tatra bahuni sutrani santi. Yatra kutrapi Plutasya avakashah asti chet tatra Plutah bhavati. केवलं राम इत्यत्र तु दूराद्धूते च इत्यनेन प्लुतः भवति, किन्तु तत्र अतोरोरप्लुतादप्लुते इत्यस्य अवसरः नास्ति. यत्र तु तादृशवर्णानां प्लुतः विधीयते तत्र अस्य अवकाशः भवति. So to fully understand, we will need to understand the whole of Pluta Prakarana, where all we get Pluta, and where a Pluta will be excluded from this sutra because of specific calling out to Aplutad Aplute. द्वितीयं सूत्रमस्ति उत्वविधानस्य हषि च इति अत्यन्तं सरलम्. अतोरोरप्लुतात् इति पूर्णम् अनुवर्तते. Instead of aplute ati, we have hashi. So पूर्वं ह्रस्व अकारे परे उत्वमासीत्, अत्र तु हश् वर्णे परे, अर्थात् मृदुव्यञ्जने परे ह्रस्व अकारात् परस्य रोः उकारादेशः विधीयते. अप्लुतात् अतः परस्य रोः उः स्यात् हषि इति सूत्रार्थः. हश् इति तु ज्ञायते. हयवरट् इत्यारभ्य जबगडदश् पर्यन्तं सर्वाणि व्यञ्जनानि तत्र स्वीक्रियन्ते. ह्रस्वाकारः, तस्मात् परः रुः, तस्मात् परः हश् वर्णः. तत्र उत् शिवर् वन्द्यः इत्यस्ति. तत्र शिव इत्यत्र ह्रस्व अकारः, अग्रे रुः, अग्रे पुनः वकारः हश् वर्णः. तत्र रोः स्थाने हषि च इत्यनेन उत्वं विधीयते. शिव उ वन्द्यः. पुनः तत्र अग्रे गुणः भवति. आद्गुणः इत्यनेन गुणे कृते शिवो वन्द्यः. पूर्वरूपं न भवति. एङः पदान्तात् अति ह्रस्व अकारे परे एव पूर्वरूपम्. अत्र पूर्वरूपस्य प्रसक्तिः नास्ति. शिवो वन्द्यः इति रूपम्. How many sutras should we mention for Shivorchyah or Shivo Vandyah in the project? The same thing. Sasajushoruhu, Atororaplatadaplute, Adgunaha and Enga Padantadati. Or Sasajushoruhu, Hashicha and Adgunaha. Okay. Tatra grahakaryam tu idameva. Atra kadachit asmabhihi अज्ञातः विसर्गसन्धिः अस्ति चेत् you can leave it for now. Mostly we have already studied all these sandhis, but if there is something which you don't know, you can let it go. Kintu atra sandhihi eva sandhau eva tatparyam. Sarvam, all the sandhis which we have studied so far. Okay. Do we have some more time? Okay. If there are any questions, I will take them, but I have not done. Is it not possible to combine both 105 and 106 to give a sutra? Even if you combine, you will still have to mention the same things. I mean, you can study ato roho aplutad aplute hashicha. You cannot reduce the number of letters because there is no pratyahara which can combine akara with the mridu vyanjanas. So whether you study it as one sutra or two sutras, it is still the same. As in, you cannot avoid anything. There is no repetition in hashicha. So there are a lot of people who are asking about aplutad aplute. As I mentioned, it is not something that you will probably understand with one go. You will need to go back and understand. Working with Tripadi is not
Very easy, as in it appears like you have understood, but it gets slipped out. So what does it have to do with Tripadi? I will just explain once more in English. But again, I'll also clarify that it is not a very important point at this level. As you progress in Vyakarana, you will understand it. The question is, he is saying at. So what does at mean? At is using a taparakarana. What does taparakarana say? Taparakarana says you can take the savarnas of tatkala. Tatkala is hrasva. So whenever there is at, whatever it sees as hrasva, it will consider. Say there is a particular case, I already explained. Say there is something called Rama, or maybe let me take a more, say Manas Shabda. Okay. So for a very simple example, where for example the tehe plutaha, the pluta prakarana we always saw, vakyasya tehe plutaha. Now this akara is converted to a pluta akara. Okay, so the Pluta Sutra is there in Tripadi, and then there is also this Sasajushoruhu, which converts this Sakara to Rutva. So you have something like this. It's a very hypothetical example. Because Pluta Vidhana is mostly done in Vaidika context, and we need to look at specific examples there. But as a general context to explain, I am using this. So there is Manas Shabda, where let us assume by some sutra the Akara gets a Pluta. Okay, and then there are different contexts in which Pluta is given. And then the Sakara is converted to Rutva. Now in this stage, supposing there is something like Asti coming ahead. Okay, now what is happening? You have Atoro Rapluta Daplute, which is a sutra which comes and looks at this. So what does it see from its viewpoint is the question. So ideally, since Atoro Rapluta Daplute is in Sapada Saptadhyayi 6.1.113, Sapada Saptadhyayim Prati Tripadi Asiddha. Both these transformations, the transformation of Rasva Akara to Pluta Akara and the transformation of Sakara to Rutva, both of these are actually Asiddha. If it is Asiddha, if both of them are Asiddha, then what would it see? It would see Manas Asti. That is all. So this sutra would directly, according to that, from the point of view of 6.113, since both the Pluta and Rutva are Asiddha by Purvatra Siddham, it sees Manas Asti. There is no Ru, so it will not operate. That is the direct thing. Now we are saying Ashrayat Siddhatvam. What are we saying? This sutra directly depends on this transformation, because the sutra specifically mentions Roho. So you need a Ro. If the sutra does not recognize Ru, it can never operate. So we are preventing asiddhatva for this particular transformation. Sakarasya rutvam asiddham na bhavati. So we are saying this is not asiddha. So what will it now see? It will see manar asti. It still does not see the pluta, right? Because pluta is asiddha. Pluta is not ashraya. Assuming Panini does not say apluta daplute. Since we are assuming that, since all of you are arguing that it is redundant, let's assume we will delete apluta daplute. What is the sutra? Ato roho ati. Ati is anuvritti. Hrasvakarat parasya roho ati pare utvam bhavati. Now, if you are looking at 6.1.113, it is being given a special access to this transformation because of Ashrayat Siddhatva, but it still does not recognize the transformation into Pluta. So what does it see effectively is, it sees Manar Asti.
because it does not know that the hrasva has been converted into a pluta. It has ataha. What does ataha say? Tatkalasya savarnasya grahanam bhavati. What is tatkala? Here is hrasva. Hrasva is tatkala because it does not know that there has been a kala transformation. So, if there is no apluta aplute, 6113 sees manar asti and it would still operate here. So, what Panini is doing is he is extending this same argument. He is specifically calling out to apluta aplute. By using the term pluta in the sutra, he is giving it special access to pluta also. Unless this sutra knows that there is something called pluta, it cannot differentiate whether it is pluta or apluta. So artificially Panini is teaching the sutra. Look, I am going to write some sutras which convert it to pluta. So you can learn to recognize pluta and avoid going to a pluta place. So this specifically calling out to apluta aplute allows Atoroho Sutra to access the Pluta transformation and recognize where Pluta conversion is happening. Originally, there was a hrasva. That is the implication. Originally, there was a hrasva. If Pluta is asiddha, then this will still view it as a hrasva and not view it as a Pluta. So that's, I think, the best I can explain at this particular stage. So, okay, you can go back and listen to it again if it is still not clear. So I am sure you will understand. Don't worry. So there is actually they say it's the trait of a bad teacher to say that okay, you will understand with time, but there are some things which do require time to digest, to understand, to for it to sink in. So what is the conclusion? The conclusion is the sutra is correct. Atoror aplutad aplute is correct. Aplutad aplute is required. But for your understanding, you can just treat it as wherever there is hrasva akara before and after r, you can apply it. What about dirgha? Dirgha doesn't come into picture because the moment we say at, it is not tatkala. So it is nowhere in the picture. There was one more question. It's a very interesting and nice question. When we have this, right, say Shivorchyaha, okay. So we have done this Shiva U Archyaha. Okay, Atoror aplutad aplute ityanena roho utvam bhavati Shiva U Archyaha. Tatah asmabhihi kim kritam tatra akara ukarayoho gunaha kritah तदनन्तरम् ओकार अकारयोः पूर्वरूपं कृतम्. अत्र प्रश्नः पूर्वमेव अस्माभिः उकार अकारयोः यणादेशः कर्तुं शक्यते वा? इको यणचि इत्यनेन किं भवति? इकः अचिपरे यण् भवति इत्यनेन तत्र वकारादेशः शिववर्च्यः इति भवति. साधुरूपं न जानीमः, कर्तुं शक्यते वा इति प्रश्नः. अत्र प्रश्ने तु तत्र पंचमी निर्देशः सप्तमी निर्देशः इत्यादि पृष्टं, but this has nothing to do with सप्तमी निर्देश और पंचमी निर्देश. उभय निर्देशे पंचमी निर्देशो बलीयान् इति तु एकस्मिन्नेव सूत्रे पंचमी विभक्तिः सप्तमी विभक्तिः अस्ति चेदेव प्रवर्तते. So forget about that. Paribhasha is not at all relevant here because it is purely talking about sutras where there is no sthani, but there is something in Panchami and something in Saptami. But this question is still relevant. Atra ad gunaha ityanena akara ukarayoho gunaha kartavyah va athava iko yanachi ityanena ukara akarayoho yanadeshah kartavyah va iti prashnah. Katham nirnayah kriyate iti. तत्र अंतरंगम बहिरंगम इति किंचिदस्ति व्याकरणे. So
very simply put, it's a very deep concept. तत्र बहुधा तस्य विवरणं क्रियते, किन्तु सामान्यतः यदा पश्यामः अन्तरङ्गम् is internal and bahirangam is external. So a sandhi within a single word. For example, atra shivar iti prithak padam asti, archyah iti prithak padam asti. अत्र यदा रेफस्य स्थाने उकारः क्रियते तदा किं भवति? शिव उ इति एकं पदम्, अर्च्यः इति भिन्नं पदम्. शिव उ इति एकमेव पदं, यतोहि तत्रैव सुप्रत्ययः, इदमेकं सुबन्तम्, इदमेकं सुबन्तम्. तत्र अकार उकारौ उभौ अपि अन्तरङ्गौ. So they are both internal to a single word, whereas the akara is bahiranga. It is in a different word. It is external, and always antaranga karya takes precedence. Okay, so we have to do guna first. Atra iko enachi iti enadeshah bahirangah means it depends on an external word as a nimitta, whereas shiva u a plus u, it is within this single word. So therefore guna will take precedence over यण्. अंतरंग बहिरंग भावः अग्रे कदाचित् व्याकरणशास्त्रे अधीयते, केनचित् पृष्टम् इत्यतः मया उक्तम्. In example of Hashicha, I think this question is repeated. I didn't want to take it, but it says Samhita is not seen between Shivo and Vandyah. See, a space does not mean absence of Samhita. Please understand, it is purely a writing convention. Whether I write as a single word, as say, just a minute, sorry. Okay. So there are a lot of cases, say Shivo Vandyah, just because I put a space between them does not mean that there is Samhita Bhanga. यत्र यत्र स्पेस अस्ति तत्र संहिता भंगः इति नियमः नास्ति संस्कृतस्य लेखन रूढ्याम्. It is purely convention. There is no nothing to prevent it or to substantiate it. यत्र यत्र संहिता अस्ति तत्र सर्वमपि मिलित्वा लेखनीयम् इति चेत् लेखितुं शक्यते. You can write everything, then you shouldn't put a space anywhere. Okay, यत्र कुत्रापि तत्र स्पेस एव नास्ति तथापि लेखितुं शक्यते, किन्तु रूढ्याम् एतादृशस्थलेषु पृथक् पृथक् पदं लिख्यते, अवगन्तुं सुलभतया भवति इत्येव. केचित् किं कुर्वन्ति, अन्यत्रापि गुरुर् एव इत्यस्ति चेत् तत्रापि गुरुर् इति विलिख्य एव इति लिखन्ति. एवमेव एतादृशमेव सर्वत्र कुर्मः इति कैश्चित् कुर्वन्ति. कैश्चित् इदमपि योजयित्वा लेखितुं शक्यते. There are no rules. In older manuscripts actually there was no space at all. कुत्रापि पदयोः मध्ये स्पेस इति पूर्वतन ताडपत्रेषु नैव दृश्यते. अत एव तेषाम् अवगमनमपि महते क्लेशाय, कुत्र भिन्नं पदमस्ति, कुत्र समानं पदमस्ति इत्यादि न ज्ञायते. मया तत्र वक्तुम् इत्युक्ते व्याकरणदृष्ट्या वक्तुं तत्र किमपि नास्ति. यदि तत्र उत्वम् अस्ति, ओकारः अस्ति, तर्हि संहिता अस्ति इत्येव तात्पर्यम्. संहिता नास्ति चेत् तत्र सन्धिः न भवति. अतः व्याकरणदृष्ट्या अत्र संहिता अस्ति इत्येव. कति पदानि इति चेत् अत्र पदद्वयम् इत्येव. सन्धिः अस्ति चेत्, संहिता अस्ति चेदपि अत्र पदद्वयमेव. शिवः इति शिवो इति एकं पदं सुबन्तं, वन्द्यः इति अपरं पदं सुबन्तं. So none of that changes by writing. So writing rules, there are no rules for writing in Samskrita, so it is purely conventional. धन्यवादाः. तर्हि अत्र समापयामः. समयः अतीत एव प्रश्नोत्तरैः. अग्रिमवर्गे वयम् अग्रे अनुवर्तयामः.
येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। धन्यवादाः ये गुरुपूर्णिमायाः शुभाशंसनानि प्रेषितवन्तः। गुरुपरम्परायाः नमस्कारं मिलित्वा. So it's an extraordinary parampara which has retained our knowledge of the Shastras through millennia. It's something which is unimaginable without that strain of the Guru Shishya Parampara. इदानीं तु सर्वमस्ति यद्यपि अहम् अत्र अस्मि प्रायः अत्र वर्गे विद्यमानस्य कस्यापि मुखं मया कदापि न दृष्टमस्ति तथापि पाठाः प्रचलन्ति इति अद्यतनं किन्तु शताद्वर्षेभ्यः पूर्वमपि यावता कष्टेन गुरवः अध्यापितवन्तः शिष्याः अधीतवन्तः इति वयं प्रायः कल्पनामपि कर्तुं न शक्नुमः। तादृशेन महता प्रयत्नेन यच्छास्त्रं यज्ञानम् अस्मभ्यं प्रदत्तमस्ति तस्य निष्कृतिः इति अस्माभिः कदापि कर्तुं न शक्यते। ऋषिऋणम् इति तु अस्माकं सर्वेषामपि अस्ति। कथञ्चित् अल्पेन प्रयत्नेन शास्त्र अध्ययनेन यथाशक्ति अध्यापनेन वयं ऋणविमुक्ताः भवितुं प्रयत्नं कुर्मः। भवद्भिः सह अहमपि मम गुरुपरम्परायाः वन्दनानि समर्पयामि।